मोहान्धकारनिवहं विनिहन्तुमीडे मूकात्मनामपि महाकवितावदान्यान् श्रीकाञ्चिदेश शिशिरीकृति जागरूकान् एकाम्रनाथतरुणी करुणावलोकान् मातर्जयन्ती ममताग्रहमोक्षणानि माहेन्द्रनीलरुचि शिक्षण दक्षिणानि कामाक्षि कल्पित जगत्त्रयरक्षणानि त्वद्वीक्षणानि वरदान विचक्षणानि आनङ्गतन्त्रविधि दर्शित कौशलानाम् आनन्दमन्द परिघूर्णित मन्थराणां तारल्यमम्ब तव ताडित कर्णसीम्नां कामाक्षि खेलति कटाक्ष निरीक्षणानां कल्लोलितेन करुणारसवेल्लितेन कल्माषितेन कमनीय मृदुस्मितेन मामञ्चितेन तव किञ्चन कुञ्चितेन कामाक्षितेन शिशिरीकुरु वीक्षितेन साहाय्यकं गतवती मुहुरर्जुनस्य मन्दस्मितस्य परितोषित भीमचेताः कामाक्षि पाण्डवचमूरिव तावकीन कर्णान्तिकं चलति हन्त कटाक्षलक्ष्मीः अस्तं क्षणन्नयतु मे परितापसूर्यम् आनन्दचन्द्रमसम् आनयतां प्रकाशं कालान्धकारसुषमां कलयन् दिगन्ते कामाक्षि कोमलकटाक्ष निशागमस्ते ताटङ्कमौक्तिकरुचाङ्कुर दन्तकान्तिः कारुण्यहस्तिप शिखामणिनादिरूढः उन्मूलयतु अशुभपादपम् अस्मदीयं कामाक्षि तावककटाक्ष मतङ्गजेन्द्रः छायाभरेण जगतां परितापहारी ताटङ्करत्नमणि तल्लज पल्लवश्रीः कारुण्यनाम विकिरन् मकरन्दजालं कामाक्षि राजति कटाक्ष सुरद्रुमस्ते सूर्याशयप्रणयिनी मणिकुण्डलांशु लौहित्यकोकनद कानन माननीया यान्ति तव स्मरहरानन कान्तिसिन्धुं कामाक्षि राजति कटाक्ष कलिन्दकन्या प्राप्नोति यं सुकृतिनं तव पक्षपातात् कामाक्षि वीक्षणविलास कलापुरन्ध्री सद्यस्तमेव किल मुक्तिवधूर्वृणीते तस्मान्नितान्तमनयोः इदमैकमत्यं यान्ति सदैव मरुताम् अनुकूलभावं भ्रूवल्लिशक्रधनुः उल्लसितारसार्द्रा कामाक्षि कौतुकतरङ्गित नीलकण्ठा कादम्बिनीव तव भाति कटाक्षमाला गङ्गाम्बसि स्मितमये तपनात्मजेव गङ्गाधरोरसि नवोत्पलमालिकेव वक्त्रप्रभासरसि शैवलमण्डलीव कामाक्षि राजति कटाक्ष रुचिच्छटाते संस्कारतः किमपि कन्दलितान् रसज्ञा केदारसीं निसुदियाम् उपभोगभाग्यान् कल्याणसूक्तिलहरी कलमाङ्कुरान्नः कामाक्षि पक्ष्मलयतु त्वदपाङ्गमेघः चाञ्चल्यमेव नियतं कलयन् प्रकृत्या मालिन्यभूः
श्रुतिपथाक्रम जागरूकः कैवल्यमेव किमु कल्पयतेन तानां कामाक्षि चित्रमपि ते करुणाकटाक्षः सञ्जीवने जननी च्यूतशिलीमुखस्य सम्मोहने शशिकिशोरकशेखरस्य संसम्बने च ममता ग्रहचेष्टितस्य कामाक्षि वीक्षणकला परमौषधं ते नीलोऽपि रागमधिकं जनयन् पुरारेः लोलोऽपि भक्तिमधिकां दृढयन् नराणां वक्रोऽपि देवि नमतां समतां वितन्वन् कामाक्षि नृत्यतु मयि त्वदपाङ्गपातः कामद्रुहो हृदययन्त्रण जागरूका कामाक्षि चञ्चल दृगञ्चल मेखला ते आश्चर्यमम्ब गजतां झटिति स्वकीय सम्पर्क एव विधुनोति समस्तबन्धान् कुण्ठीकरोतु विपदं मम कुञ्चितभ्रू चापाञ्चितश्रितविदेह भवानुरागः रक्षोपकारमनिशं जनयन् जगत्यां कामाक्षि राम इव ते करुणाकटाक्षः श्रीकामकोटि शिवलोचन शोषितस्य शृङ्गारबीजविभवस्य पुनः प्ररोहे प्रेमाम्बसार्द्रमचिरात् प्रचुरेण शङ्के केदारमम्ब तव केवल दृष्टिपातं माहात्म्यशेवधिरसौ तव दुर्विलङ्घ्य संसारविन्द्यगिरि कुण्ठन केलिचुञ्चुः दैर्याम्बुधिं पशुपतेः चुलकीकरोति कामाक्षि वीक्षण विजृम्भण कुम्भजन्मा पीयूषवर्ष शिशिरा स्फुटदुत्पलश्री मैत्री निसर्गमधुरा कृततारकाप्तिः कामाक्षि संसृतवती वपुरष्टमूर्तेः ज्योत्स्नायते भगवती त्वदपाङ्गमाला अम्बस्मर प्रतिभटस्य वपुर्मनोज्ञम् अम्भोजकाननमिव अञ्छितकण्टकाभं भृङ्गीव चुम्बति सदैव सपक्षपात कामाक्षि कोमलरुचिः त्वदपाङ्गमाला केशप्रभापटलनील वितानजाले कामाक्षि कुण्डलमणि छविदीपशोभे शङ्के कटाक्षरुचिः अङ्गतले कृपाख्यां शैलूषिका नटति शङ्करवल्लभेते अत्यन्तशीतलम् अथन्द्रयतु क्षणार्धम् अस्तोकविभ्रमम् अनङ्गविलासकन्दम् अल्पस्मिताधृतम् अपारकृपाप्रवाहम् अक्षिप्ररोहमचिरान् मयि कामकोटि मन्दाक्षरागतरलीकृति पारतन्त्र्यात् कामाक्षि मन्थरतरां त्वदपाङ्गडोलाम् आरुह्य मन्दमति कौतुकशालिचक्षुः आनन्दमेति मुहुः अर्धशशाङ्कमौळेः त्रयम्बकं त्रिपुरसुन्दरी हर्म्यभूमिः अङ्गं विहारसरसि करुणाप्रवाहः दासाश्यवासवमुखाः परिपालनीयं कामाक्षि विश्वमपि वीक्षण भूभृतस्ते वागीश्वरी सहचरी नियमेन लक्ष्मीः भ्रुवल्लरी वशकरी भुवनानि गेहं रूपं त्रिलोकनयनामृतम् अम्ब तेषां कामाक्षि येषु तव वीक्षण पारतन्त्री माहेश्वरं झटिति
मानसमीनमम्ब कामाक्षि धैर्यजलधौ नितरां निमग्नं जालेन शृङ्खलयति त्वदपाङ्गनाम्ना विस्तारितेन विषमायुधदाशकोऽसौ उन्मत्त्यबोध कमलाकरमम्बजाड्य स्तम्भेरमं मम मनो विपिने भ्रमन्तं कुण्ठीकुरुष्व तरसा कुटिलाग्रसीम्ना कामाक्षि तावककटाक्ष महाङ्कुशेन उद्वेलितस्तबकितैर्ललितैर्विलासैः उत्थाय देवि तव गाढकटाक्षकुञ्जात् दूरं पलाययतु मोहमृगीकुलं मे कामाक्षि सत्वरम् अनुग्रह केसरीन्द्रः स्नेहार्दितां विदलितोत्पल कान्तिचोरां जेतारमेव जगदीश्वरी जेतु कामः मानोद्धतो मकरकेतुरसौ धुनीते कामाक्षि तावककटाक्ष कृपाणवल्लीं श्रौतीं व्रजन्नपि सदा सरणिं मुनीनां कामाक्षि सन्ततमपि स्मृतिमार्गगामी कौटिल्यमम्ब कथम् अस्थिरतां च दत्ते चौर्यं च पङ्कजरुचां त्वदपाङ्गपातः नित्यं श्रुतेः परिचितौ यतमानमेव नीलोत्पलं निजसमीप निवासलोलं प्रीत्यैव पाठयति वीक्षणदेशिकेन्द्रः कामाक्षि किन्तु तव कालिम सम्प्रदायं भ्रान्त्वा मुहुस्तबकित स्मितफेनराशौ कामाक्षि वक्त्ररुचि सञ्चय वारिराशौ आनन्दति त्रिपुरमर्दन नेत्रलक्ष्मीः आलम्ब्य देवि तव मन्दमपाङ्गसेतुं श्यामा तव त्रिपुरसुन्दरी लोचनश्रीः कामाक्षि कन्दलित मेदुरतारकान्तिः ज्योत्स्नावती स्मितरुचापि कथं तनोति स्पर्धामहो कुवलयैश्च तथा चकोरैः कालाञ्जनं च तव देवी निरीक्षणं च कामाक्षि साम्यसरणिं समुपैति कान्त्या निःशेषनेत्रसुलभं जगतीषु पूर्वम् अन्यत्र नेत्रसुलभं तुहिनाद्रिकन्ये धूमाङ्कुरो मकरकेतन पावकस्य कामाक्षि नेत्ररुचि नीलिम चातुरीते अत्यन्तमद्भुतमिदं नयनत्रयस्य हर्षोदयं जनयते हरिणाङ्कमौळेः आरम्भलेशसमये तव वीक्षणस्य कामाक्षि मूकमपि वीक्षणमात्रनम्रं सर्वज्ञता सकललोकसमक्षमेव कीर्तिस्वयं वर्णमाल्यवती वृणीते कालाम्बुवाह इव ते परितापहारी कामाक्षि पुष्करमदः कुरुते कटाक्षः पूर्वः परं क्षणरुचा समुपैति मैत्रीम् अन्यस्तु सन्ततरुचिं प्रकटीकरोति सूक्ष्मेऽपि दुर्गमतरेऽपि गुरुप्रसाद साहाय्यकेन विचरन् अपवर्गमार्गे संसारपङ्कनिचये न पतत्यमुं ते कामाक्षि गाढमवलम्ब्य कटाक्षयष्टिम् कामाक्षि सन्ततमसौ हरिनीलरत्न स्तम्भे कटाक्षरुचि
पुञ्जमये भवत्याः बद्धोऽपि भक्तिनिगलैः मम चित्तहस्ति स्तम्भं च बन्धमपि मुञ्चति हन्तचित्रं कामाक्षि काष्ण्यमपि सन्ततमञ्जनं च बिभ्रन्निसर्गतरलोऽपि भवत्कटाक्षः वैमल्यमन्वगम् अनञ्जनतां च भूयः स्थैर्यं च भक्तहृदयाय कथं ददाति मन्दस्मितस्तबकितं मणिकुण्डलांशु सोमप्रवालरुचिरं शिशिरीकृताशं कामाक्षि राजति कटाक्ष रुचेः कदम्बम् उद्यानमम्बकरुण हरिणे क्षणायाः कामाक्षि तावक कटाक्ष महेन्द्रनील सिंहासनं शितवतो मकरध्वजस्य साम्राज्यमङ्गलविधौ मणिकुण्डलश्रीः नीराजनोत्सव तरङ्गितदीपमाला मातः क्षणं स्नपय मां तव वीक्षितेन मन्दाक्षितेन सुजनैरपरोक्षितेन कामाक्षि कर्म तिमिरोत्कर भास्करेण श्रेयस्करेण मधुपत्युति तस्करेण प्रेमापगापयसि मज्जनमारचय्य युक्तस्मितां सुकृत भस्म विलेपनेन कामाक्षि कुण्डलमणि द्युतिभिर्जटालः श्रीकण्ठमेव भजते तव दृष्टिपातः कैवल्यदाय करुणरसकिङ्कराय कामाक्षि कन्दलित विभ्रम शङ्कराय आलोकनाय तव भक्त शिवङ्कराय मातर्नमोऽस्तु परतन्त्रित शङ्कराय साम्राज्यमङ्गलविधौ मकरध्वजस्य लोलालकालिकृत तोरणमाल्यशोभे कामेश्वरी प्रचलदुत्पलवैजयन्ती चातुर्यमेति तव चञ्चल दृष्टिपातः मार्गेण मञ्जुकच कान्तितमोवृतेन मन्दायमानगमन मदनातुरासौ कामाक्षि दृष्टिरयते तव शङ्कराय सङ्केतभूमिमचिरात् अभिसारिकेव व्रीडानुवृत्ति रमणीकृत साहचर्या शैवालितां गलरुचा शशिशेखरस्य कामाक्षि कान्तिसरसीं त्वदपाङ्गलक्ष्मीः मन्दं समाश्रयति मज्जनखेलनाय काषायमंशुकमिव प्रकटं ददानः माणिक्यकुण्डलरुचिं ममता विरोधी श्रुत्यन्तसीमनिरतः सुतरां चकास्ति कामाक्षि तावक कटाक्ष यतीश्वरोऽसौ पाषाण एव हरिनीलमणिर्दिनेषु प्रम्लानतां कुवलयं प्रकटीकरोति नैमित्तिको जलदमे च किमा ततस्ते कामाक्षि शून्यम् उपमानम् अपाङ्गलक्ष्म्याः शृङ्गारविभ्रमवती सुतरां सलज्जा नासाग्रमौक्तिकरुचा कृतमन्दहासा श्यामा कटाक्षसुषमा तव युक्तमेतत् कामाक्षि चुम्बति दिगम्बर वक्त्रबिम्बं नीलोत्पलेन मधुपेन च दृष्टिपातः कामाक्षि तुल्य इति ते कथमामनन्ति
शैत्येन निन्दति यतु अन्वगमिन्दुपादान् पाथोरुहेण यदसौ कलहायते च ओष्ठप्रभापटलविद्रुम मुद्रिते ते ब्रूवल्लिवीचिसुभगे मुखकान्तिसिन्धौ कामाक्षि वारिभर पूरणलम्बमान कालाम्बुवागसरणिं लभते कटाक्षग मन्दस्मितैर्धवलिता मणिकुण्डलंशु सम्पर्कलोहितरुचिः त्वदपाङ्गधारा कामाक्षि मल्लिकुसुमैः नवपल्लवैश्च नीलोत्पलैश्च रचितेव विभाति माला कामाक्षि शीतलकृपा रसनिर्झराम्बः सम्पर्कपक्ष्मलरुचिः त्वदपाङ्गमाला गोभिः सदा पुररिपोः अभिलक्ष्यमाणा दूर्वाकदम्बक विडम्बनं मातनोति हृत्पङ्कजं मम विकासयतु प्रमुष्णन् उल्लासमुत्पलरुचेः तमसां निरोधा दोषानुषङ्गजडतां जगतां धुनानः कामाक्षि वीक्षणविलास दिनोदयस्ते चक्षुर्विमोहयति चन्द्रविभूषणस्य कामाक्षि तावककटाक्ष तमः प्ररोहः प्रत्यङ्मुखं तु नयनं स्तिमितं मुनीनां प्राकाश्यमेव नयतीति परं विचित्रं कामाक्षि वीक्षणरुचा युधि निर्जितं ते नीलोत्पलं निरवशेष गताभिमानम् आगत्य तत्परिसरं श्रवणावतं स व्याजेन नूनम् अभयार्थनम् आतनोति आश्चर्यमम्ब मदनाभ्युदयावलम्बः कामाक्षि चञ्चल निरीक्षण विभ्रमस्ते धैर्यं विधूय तनुते हृदि रागबन्धं शम्भो सदेव विपरीत तया मुनीनां जन्तो सकृत् प्रणमतो जगदीट्यतां च तेजस्वितां च निशितां च मतिं सभायां कामाक्षिमाक्षिख झरीमिव वैखरीं च लक्ष्मीं च पक्ष्मलयति क्षणवीक्षणं ते कादम्बिनी किमयतेन जलानुषङ्गं भृङ्गावली किमुररी कुरुतेन पद्मं किं वा कलिन्दतनया सगतेन भङ्गं कामाक्षि निश्चयपदं न तवाक्षि लक्ष्मीः काकोलपावकतृणी कर्णेऽपि दक्षग कामाक्षि बालक सुधाकर शेखरस्य अत्यन्तशीतलतमोऽपि अनुपारतं ते चित्तं विमोहयति चित्रमयं कटाक्षः कार्पण्यपूर परिवर्धितम् अम्बमोह कन्दोद्गतं भवमयं विषपादपं मे तुङ्गं छिनत्तु तुहिनाद्रिसुते भवत्याः काञ्चीपुरेश्वरी कटाक्षकुठारधारा कामाक्षि घोरभवरोग चिकित्सनार्थम् अभ्यर्थदेशिककटाक्ष विषक्प्रसादात् तत्रापि देवी लभते सुकृती कदाचित् अन्यस्य दुर्लभम् अपाङ्गमहौषधं ते कामाक्षि देशिककृपाङ्कुर माश्रयन्तः नानातपो नियमन शितपाशबन्धाः वासालयं तव कटाक्षममुं महान्तः लब्ध्वा सुखं समधियग विचरन्ति लोके साकूतसंलपित संभृतमुग्धहासं
व्रीडानुरागसहचारी विलोकनं ते कामाक्षि कामपरिपन्थिनी मारवीर साम्राज्यविभ्रमदशां सफलीकरोति कामाक्षि विभ्रमबलैक निधिर्विधाय ब्रुवल्लि चापकुटिलीकृतिम् एव चित्रं स्वाधीनतां तव निनाय शशाङ्कमौळेः अङ्गार्धराज सुखलाभम् अपाङ्गवीरः कामाङ्कुरैकनिलयः तव दृष्टिपातः कामाक्षि भक्तमनसां प्रददाति कामान् रागान्वितः स्वयमपि प्रकटीकरोति वैराग्यमेव कथमेष महामुनीनां कालाम्बुवाहनिवहैः कलहायते ते कामाक्षि कालिममदेन सदा कटाक्षः चित्रं तथापि निरताम् अमुमेव दृष्ट्वा सोत्कण्ठ एव रमते किल नीलकण्ठः कामाक्षि मन्मथरिपुं प्रतिमारताप मोहान्धकारजलदा गमनेन नृत्यन् दुष्कर्म कञ्चुकिकुलं कबलीकरोतु व्यामिश्रमे चकरुचिः त्वदपाङ्गकेकी कामाक्षि मन्मथरिपोः अवलोकनेषु कान्तं पयोजमिव तावकमक्षिपातं प्रेमागमो दिवसवद् विकचीकरोति लज्जाभरो रजनिवन् मुकुलीकरोति मूको विरिञ्चति परं पुरुषः कुरूपः कन्दर्पति त्रिदश राजति किं पचानः कामाक्षि केवलम् उपक्रमकाल एव लीलातरङ्गितकटाक्ष रुचक्षणं ते नीलालका मधुकरन्ति मनोज्ञनासा मुक्तारुचः प्रकटकन्द बिसाङ्कुरन्ति कारुण्यमम्बमकरन्दति कामकोटि मन्ये ततः कमलमेव विलोचनं ते आकाङ्क्ष्यमाणफलदान विचक्षणाय कामाक्षि तावककटाक्षक कामधेनोः सम्पर्क एव कथमम्ब विमुक्तपाश बन्धास्फुटं तनुभृतः पशुतां त्यजन्ति संसारघर्मपरिताप जुषां नराणां कामाक्षि शीतलतराणि तवेक्षितानि चन्द्रातपन्ति घनचन्दनकर्दमन्ति मुक्ता गुणन्ति हिमवारी निषेचनन्ति प्रेमाम्बुराशि सतत स्नपितानि चित्रं कामाक्षि तावककटाक्ष निरीक्षणानि सन्दुक्षयन्ति मुहुः इन्धनराशिरीत्या मारद्रुहो मनसि मन्मथ चित्रभानुं कालाञ्जनप्रतिभटं कमनीयकान्त्या कर्दर्पतन्त्रकलया कलितानुभावं काञ्चीविहाररसिके कलुषार्तिचोरं कल्लोलयस्त्वमयिते करुणाकटाक्षं क्रान्तेन मन्मथमदेन विमोह्यमान स्वान्तेन च्यूततरुमूल गतस्य पुंसः कान्तेन किञ्चिदवलोकय लोचनस्य प्रान्तेन मां जननि काञ्चीपुरी विभूषे कामाक्षि केऽपि सुजनाः त्वदपाङ्गसङ्गे कण्ठेन कन्दलित कालिम सम्प्रदायाः उत्तंसकल्पित चकोरकुटुम्बपोषा नक्तं दिवप्रसवभू
नयना भवन्ति नीलोत्पलप्रसवकान्ति निदर्शनेन कारुण्यविभ्रमजुषा तव वीक्षणेन कामाक्षि कर्मजलधेः कलशीसुतेन पाशत्रयाद्वयममी परिमोचनीयाः अत्यन्तचञ्चलम् अकृत्रिममञ्जनं किं झङ्कारभङ्गिरहिता किमु भृङ्गमाला धूमाङ्कुरः किमु हुताशनसङ्गहीनः कामाक्षि नेत्ररुचि नीलिमकन्दलीते कामाक्षि नित्यमयम् अञ्जलिरस्तु मुक्ति बीजाय विभ्रममदोदय घूर्णिताय कन्दर्पदर्प पुनरुद्भवसिद्धिदाय कल्याणदाय तव देवी दृगञ्चलाय दर्पाङ्कुरो मकरकेतन विभ्रमाणां निन्दाङ्कुरो विदलितोत्पल चातुरीणां दीपाङ्कुरो भवतमिश्रकदम्बकानां कामाक्षि पालयतु मां त्वदपाङ्गपातः कैवल्यदिव्यमणि रोहणपर्वतेभ्यः कारुण्यनिर्झरपयः कृतमञ्जनेभ्यः कामाक्षि किङ्करित शङ्करमानसेभ्यः तेभ्यो नमोऽस्तु तव वीक्षण विभ्रमेभ्यः अल्पीय एव नवम् उत्पलमम्बहीना मीनस्य वा सरणिः अम्बुरुहां च किं वा दूरे मृगीदृक् असमञ्जसमञ्जनं च कामाक्षि वीक्षणरुचौ तव तर्कयामः मिश्रीभवद्वसित पङ्किलशङ्करोरग सीमाङ्गणे किमपि रिङ्खणमादधानः हेलावधूतललित श्रवणोत्पलोऽसौ कामाक्षि बाल इव राजति ते कटाक्षः प्रौढीकरोति विदुषां नवसूक्तिधाटी चूताटवीषु बुधकोकिल लाल्यमानं माद्वीरसं परिमलं च निरर्गलं ते कामाक्षि वीक्षणविलास वसन्तलक्ष्मीः कूलङ्कषं वितनुते करुणाम्बुवर्षी सारस्वतं सुकृतिनग सुलभं प्रवाहं तुच्छीकरोति यमुनाम्बुतरङ्गभङ्गीं कामाक्षि किं तव कटाक्ष महाम्बुवागः जागर्ति देवी करुणा शुकसुन्दरी ते ताटङ्करत्नरुचि दाडिमखण्डशोणे कामाक्षि निर्भरकटाक्ष मरीचिपुञ्ज माहेन्द्रनीलमणि पञ्जर मध्यभागे कामाक्षि सत्कुवलयस्य सगोत्रभावात् आक्रामति श्रुतिमसौ तव दृष्टिपातः किं च स्फुटं कुटिलतां प्रकटीकरोति भ्रूवल्लरी परिचितस्य फलं किमेतत् एषा तवाक्षि सुषमा विषमायुधस्य नाराचवश्यलहरी नगराजकन्ये शङ्के करोति शतधा हृदि धैर्यमुद्रां श्रीकामकोटियदसौ शिशिरांशुमौळेः बाणेन पुष्पधनुषः परिकल्प्यमान त्राणेन भक्तमनसां करुणाकरेण कोणेन कोमलदृशग तव कामकोटि शोणेन शोषय शिवे मम शोकसिन्धुं
मारद्रुगा मुकुटसीमनि लाल्यमाने मन्दाकिनी पयसिते कुटिलं चरिष्णुः कामाक्षि कोपरवसात् बलमानमीन सन्देहमङ्कुरयति क्षणमक्षिपातः कामाक्षि संवलित मौक्तिककुण्डलांशु चञ्चस्सितश्रवण चामर चातुरीकः संबे निरन्तरम् अपाङ्गमये भवत्या बद्धश्चकास्ति मकरध्वज मत्तहस्ति यावत् कटाक्षरजनी समयागमस्ते कामाक्षि तावदचिरान् नमतां नराणाम् आविर्भवत्यमृत दीधिति बिम्बमम्ब संविन्मयं हृदयपूर्व गिरीन्द्रशृङ्गे कामाक्षि कल्पविटपीव भवत्कटाक्षः दित्सुः समस्तविभवं नमतां नराणां भृङ्गस्य नीलनलिनस्य च कान्तिसम्पत् सर्वस्वमेव हरतीति परं विचित्रम् अत्यन्तशीतलम् अनर्गलकर्मपाक काकोलहारिसुलभं सुमनोभिरेतत् पीयूषमेव तव वीक्षणमम्ब किं तु कामाक्षि नीलमिद मिथ्ययमेव भेदः अज्ञातभक्तिरसम् अप्रसरद्विवेकम् अत्यन्तगर्वम् अनधीत समस्तशास्त्रम् अप्राप्तसत्यम् असमीपगतं च मुक्तेः कामाक्षि मामवतु ते करुणाकटाक्षः पातेन लोचनरुचेः तव कामकोटि पोतेन पातकपयोधि भयातुराणां पूतेन तेन नवकाञ्चनकुण्डलांशु बीतेन शीतलय भूधर कन्यके मां शुभम्।